ओम गणपती अथर्वशीर्ष। ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं हर्तासि त्वमेव केवलं दातासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यं वृत्तमोचमि सत्यमोचमि अवत्वमाम् अववक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानुचनमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोदरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवदरातात् सर्वत्वं मां पाहि पाहि समन्तात् त्वं मान्मास्तं चिन्मय त्वम् आनन्दमय ब्रह्ममय त्वं सच्चिदानन्दात् विद्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमय विज्ञानमयसि सर्वं जगदिदं तत्त्वजायते सर्वं जगदिदं त्वयि लीयमेषति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारिवात्पदानि त्वं गुणत्रयात्येतः त्वं कालत्रयात्येतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्तं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मपूर्वास्वरं गणादीन पूर्वमुच्चार्य वर्णादीन तदनन्तरम् अनुस्वार परतरः अर्दिन्दुलिसितं तारेण रुद्धम् एतत्तमूलं स्वरूपं गकार पूर्वरूपम् अकार मध्यम रूपं मनुस्वारा शान्तिरूपं बिन्दुत्तररूपं नादस्फुंगारं सविदा संदेश श्रेष्ठ गणेश विद्या गणपुरुषिणी चतुर्गागिरी छन्दः गणपति देवता ओम गण गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात् एकदन्तं चतुरस्रं पाशमुखश्रदं श्रदं चोदं हस्तविभ्राणमुक्षध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गदत्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारमच्युतम् आविर्भूतिं च सृष्टिरादौ प्रकृतिः पुरुषात् परम् एवं धीमहि नित्यं सवियो विनम्रः नमो व्रातपते नमो गणपते नमः प्रमथपते नमस्ते स्थूलम्बधरा एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्ते नमो